भारद्वाजवतौपगायन सुधी शाण्डिल्यमौञ्ज्यायनान् पञ्चर्षीन् सह कौशिकान् कुलगुरून् वन्दे महायोगिनः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यत्विरतवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। हरिः ओं तत्सत्। श्री गोविंद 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 अस्य श्री भगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठिसंवत्सराणां मध्ये श्रीक्रोधिनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षे द्वितीयायां शुभतिथौ भृगुवासरयुक्तायां पूर्वफल्गुणी नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण सकलविशेषण विशिष्टायाम् अस्यां द्वितीयायां शुभतिथौ श्रीभगवतः श्रीवासुदेवस्य दिव्याज्ञया श्रीवासुदेव श्रीवासुदेवस्य दिव्याज्ञया श्रीवासुदेव प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीभूमिनीला पद्मावती नायिका समेत श्री श्रीनिवासस्वामी सन्निधौ अस्याः देवदेव्याः भगवत्याः श्री पद्मावती महालक्ष्म्याः प्रीत्यर्थम् राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमार्थं వైవాహిక మహోత్సవ కర్మణి కళ్యాణోత్సవానికి సమర్పించుకున్న ఉభయదాతలు మీ గోత్రం పేరు నక్షత్రం మీ శ్రీమతి యొక్క పేరు నక్షత్రము మరియు మీ పిల్లల యొక్క పేరు నక్షత్ర రాశిని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాం. सर्वेषां भक्तानां क्षेमस्थैर्य वीर्यविजय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूल सिद्ध्यर्थं अरोगदृढगात्रवज्र शरीरता सिद्ध्यर्थं चिन्तित मनोरथ सिद्ध्यर्थं श्री पद्मावती नायिका समेत श्रीनिवास स्वामी परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं श्री पद्मावती महालक्ष्म्याः सन्निधौ श्रीपांचरात्र भगवत्शास्त्रोक्त विधानेन कल्याण महोत्सवम् आचार्य मुखेन करिष्ये। श्री पद्मावती प्रीयतां प्रीयतां भगवती पद्मावती। मंगलवाद्यम्।
श्रीगुरुभ्यो नमः। हरिः ओम्। यत् कलया ते शफेन ते क्रीणानि इति पनेत अगो अर्घमित्यगो अर्घम् सोमं कुर्यात् अगो अर्घमित्यगो अर्घम् यजमानम् अगो अर्घमित्यगो अर्घम् अध्वर्युं गोः तु महिमानम् न अवेति तिरेत् गवाते क्रीणानि इति एव ब्रूयात् गो अर्घमिति गो अर्घम् एव सोमं करोति गो अर्घमिति गो अर्घम् यजमानम् गो अर्घमिति गो अर्घम् अध्वर्युं न गोः महिमानम् अवेति तिरति अजया क्रीणाति सतपसमिति स तपसम् एव एनं क्रीणाति हिरण्येन क्रीणाति स शुक्रमिति स शुक्रम् एव एनं क्रीणाति धेन्वा क्रीणाति साशिरमिति स आशिरम् एव एनं क्रीणाति ऋषभेण क्रीणाति सेन्द्रमिति स इन्द्रम् एव एनं क्रीणाति अनडुः क्रीणाति वह्निः वै अनड्वान् वह्निना एव वह्नि यज्ञस्य क्रीणाति मिथुनाभ्यां क्रीणाति मिथुनस्य अवरुद्ध्य इत्यवरुद्ध्यै वाससा क्रीणाति सर्वदेवत्यमिति सर्वदेवत्यं वै वासः सर्वाभ्यः एव एनं देवताभ्यः क्रीणाति दशासमिति पद्यन्ते दश अक्षरेति दश अक्षरा विराडिति विराट् अन्नं विराडिति विराट् विराजेति विराजा एव अन्नाद्यमित्यन्न अद्यम् अवेति रुन्धे तपसः तनूः असि प्रजापतेरिति प्रजापतेः वर्णः इति आह पशुभ्य इति पशुभ्यः एव तत् अध्वर्युः नीति नुते आत्मनः अनाब्रस्कायेत्यनाब्रस्काय गच्छति श्रियं प्रेति पशून् आप्नोति यः एवं वेद शुक्रं ते शुक्रेण क्रीणामि इति आह यथा यजुरिति यथा यजुः एव एतत् देवाः वै येन हिरण्येन सोमम् अक्रीणन् तत् अभीषहेत्यभिसः पुनः एति अददत कः हि तेजसा विक्रेष्यत इति विक्रेष्यते इति येन हिरण्येन सोमं क्रीणीयात् तत् अभीषहेत्यभिसः पुनः एति ददीत तेजः एव आत्मन् धत्ते अस्मे इति ज्योतिः सोमविक्रयिनीति सोमविक्रयिनी तमः इति आह ज्योतिः एव यजमाने दधाति तमसा सोमविक्रयिणमिति सोमविक्रयिणम् अर्पयति यत् अनुपग्रथ्येत्यनुपग्रथ्य हन्यात् दन्दशूका आह तां समां सर्पाः स्युः इदम् अहं सर्पाणां दन्दशूकानां ग्रीवाः उपेति ग्रथ्नामि इति आह अदन्दशूकाः तां समां सर्पाः भवन्ति तमसा सोमविक्रयिणमिति सोमविक्रयिणं विद्यति स्वाना भ्राजा इति आह एते वै अमुष्मिन् लोके सोमम् अरक्षन् तेभ्यः अधीति सोमम् एति अहरन् यत् एतेभ्यः सोमक्रयणानिति सोमक्रयणान् न अनुदिशेदित्यनुदिशेत् अक्रीतः अस्य सोमः स्यात् न अस्य एते अमुष्मिन् लोके सोमं रक्षेयुः यत् एतेभ्यः सोमक्रयणानिति सोमक्रयणान् अनुदिशतीत्यनुदिशति क्रीतः अस्य सोमः भवति एते अस्य
अमुष्मिन् लोके सोमं रक्षन्ति वारुणः वै क्रीतः सोमः उपनद्ध इत्युपनद्धः मित्रः नः एति इहि सुमित्रधा इति सुमित्राधः इति आह शान्त्यै इन्द्रस्य ऊरुम् एति विश दक्षिणम् इति आह देवाः वै यं सोमम् अक्रीणन् तम् इन्द्रस्य ऊरौ दक्षिणे एति असादयन् एषः खलु वै एतरिः इन्द्रः यः यजते तस्मात् एवम् आह उदिति आयुषा स्वायुषेति सु आयुषा इति आह देवता आह एव अन्वारभ्येत्यनो आरभ्य उदिति तिष्ठति उरु अन्तरिक्षम् अन्विति इहि इति आह अन्तरिक्षदेवत्य इत्यन्तरिक्ष देवत्यः हि एतरिः सोमः अदित्याः सदः असि अदित्याः सदः एति सीदा इति आह यथा यजुरिति यथा यजुः एव एतत् वीति वै एनम् एतत् अर्धयति यत् वारुणं सन्तं मैत्रं करोति वारुण्या ऋचा एति साधयति स्वया एव एनं देवतया समिति अर्धयति वाससा पर्याणह्यतीति परि आनश्यति सर्वदेवत्यमिति सर्वदेवत्यं वै वासः सर्वाभिः एव एनं देवताभिः समिति अर्धयति अथो इति रक्षसाम् अपहत्या इत्यपहत्यै वनेषु वीति अन्तरिक्षं तथा न इति आह वनेषु हि वीति अन्तरिक्षं तथा न वाजम् अर्वत्स्वित्यर्वत्सु इति आह वाजम् हि अर्वत्स्वित्यर्वत्सु पयः अग्निजासु इति आह पयः हि अग्निजासु हृत्स्विति हृतुसु क्रतुम् इति आह हृत्स्विति हृतुसु हि क्रतुम् वरुणः विक्षु अग्निम् इति आह वरुणः हि विक्षु अग्निम् दिवि सूर्यम् इति आह दिवि हि सूर्यम् सोमम् अद्रौ इति आह ग्रावाणः वै अद्रयः तेषु वै एषः सोमं दधाति यः यजते तस्मात् एवम् आह उदिति ऊत्यं जातवेदसमिति जातवेदसम् इति सौर्या कृष्णाजिनमिति कृष्णा अजिनं प्रत्यानह्यतीति प्रति आनह्यति रक्षसाम् अपहत्या इत्यपहत्यै उस्रौ एति इतं धूरुषाः विति धूः साहौ इति आह यथा यजुरिति यथा यजुः एव एतत् प्रेतीच्यवस्व भुवः पते इति आह भूतानां हि एषः पतिः विश्वानि अभीति धामानि इति आह विश्वानि हि एषः अभीति धामानि प्रच्यवत इति प्रच्यवते मा त्वा परिपरीति परि परिविदत् इति आह यत् एव अधः सोमम् आह्रियमाणमित्या आह्रियमाणं गन्धर्वः विश्वावसुरिति विश्वावसुः पर्यमुष्णादिति परि अमुष्णात् तस्मात् एवम् आह अपरिमोषायेत्यपरिमोषाय यजमानस्य स्वस्त्ययनीति स्वस्ति अयनी असि इति आह यजमानस्य एव एषः यज्ञस्य अन्वारम्भ इत्यनु आरम्भः अनवच्छित्या इत्यनवच्छित्यै वरुणः वै एषः यजमानम् अभि एति एति यत् क्रीतः सोमः उपनद्ध इत्युपनद्धः तमः मित्रस्य वरुणस्य चक्षसे इति आह शान्ति एति सोमं वहन्ति अग्निना प्रतीति तिष्ठते तौ सम्भवन्ताविति सम्भवन्तौ यजमानम् अभिसमिति भवतः
पुरा खलु वाव एषः मेधाय आत्मानम् आरभ्याचरति यः दीक्षितः यत् अग्निशोमीयमित्यग्नि सोमीयम् पशुम् आलभत आलभते आत्मनिष्क्रयण आत्मा निष्क्रयणः एव अस्य सः तस्मात् तस्य न आश्यं पुरुषनिष्क्रयण इति पुरुषनिष्क्रयणः इव हि अथो इति खलु आहुः अग्निशोमाभ्यामित्यग्नि सोमाभ्यां वै इन्द्रः वृत्रम् अहन् इति यत् अग्निशोमीयमित्यग्नि सोमीयं पशुम् आलभत आलभते वार्त्रघ्न इति वार्त्राघ्नः एव अस्यासः तस्मात् उ आश्यं वारुण्या ऋचा परीति चरति स्वया एव एनं देवतया परीति चरति ॐ यत् उभौ विमुच्येति विमुच्य आतिथ्यं गृह्णीयात् यज्ञं वीति छिन्द्यात् यत् उभौ अविमुच्येत्यविमुच्य यथा अनागतायेत्यनागताय आतिथ्यं क्रियते एतादृक् एव तत् विमुक्त इति विमुक्तः अन्यः अनड्वान् भवति अविमुक्त इत्यविमुक्तः अन्यः अथ आतिथ्यं गृह्णाति यज्ञस्य सन्तत्या इति सन्तत्यै पत्नी अन्वारभत इत्यनु आरभते पत्नी हि पारीणश्यस्येति पारीणश्यस्य ईशे पत्न्या एव अनुमतमित्यनुमतं निरति वपति यत् वै पत्नी यज्ञस्य करोति मिथुनं तत् अथो इति पत्न्याः एव एषः यज्ञस्य अन्वारम्भ इत्यनु आरम्भः अनवच्छित्य इत्यनवच्छित्यै यावद्भिरिति यावद्भिः वै राजा अनुचरैरित्यनुचरैः आगच्छतीत्या आगच्छति सर्वेभ्यः वै तेभ्यः आतिथ्यं क्रियते छन्दागंसि खलु वै सोमस्य राज्ञः अनुचराणीत्यनुचराणि अग्नेः आतिथ्यं सी विष्णवे त्वा इति आह गायत्र्यै एव एतेन करोति सोमस्य आतिथ्यम् असि विष्णवे त्वा इति आह तृष्टुभे एव एतेन करोति अतिथेः आतिथ्यम् असि विष्णवे त्वा इति आह जगत्यै एव एतेन करोति अग्नये त्वा राजस्पोषदावुण्ण इति राजस्पोषदावुण्णे विष्णवे त्वा इति आह अनुष्टुभ इत्यनुस्तुभे एव एतेन करोति श्येनाय त्वा सोमभृत इति सोमाभृते विष्णवे त्वा इति आह गायत्र्यै एव एतेन करोति पञ्चाकृत्वः गृह्णाति पञ्चाक्षरेति पञ्चा अक्षरा पङ्क्तिः पाङ्क्तः यज्ञः यज्ञम् एव अवेति रुन्धे ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् गायत्र्यै उभयतः आतिथ्यस्य क्रियते इति यत् एव अधः सोमम् एति अहरत् तस्मात् गायत्र्यै उभयतः आतिथ्यस्य क्रियते पुरस्तात् च उपरिष्टात् च शिरः वै एतत् यज्ञस्य यत् आतिथ्यं नवकपाल इति नवकपालः पुरोडाशः भवति तस्मात् नवधेति नवधा शिरः विस्यूतमिति विस्यूतम् नवकपाल इति नवकपालः पुरोडाशः भवति ते त्रयः त्रिकपाला इति त्रिकपालाः त्रिवृतेति त्रिवृता स्तोमेन सम्मिता इति सम्मिताः तेजः त्रिवृदिति त्रिवृत् तेजः एव यज्ञस्य शीर्षन् दधाति
नवकपाल इति नवकपालः पुरोडाशः भवति ते त्रयः त्रिकपाला इति त्रिकपालाः त्रिवृतेति त्रिवृता प्राणेनेति प्राणेन सम्मिता इति सम्मिताः त्रिवृतिति त्रिवृत वै प्राण इति प्राणः त्रिवृतमिति त्रिवृतम् एव प्राणमिति प्राणम् अभिपूर्वमित्यभिपूर्वम् यज्ञस्य शीर्षन् दधाति प्रजापतेरिति प्रजापतेः वै एतानि पक्ष्माणि यत् अश्वबाला इत्यश्वबालाः ऐक्षवी इति तिरश्ची इति यत् आश्वबाल इत्याश्वबालः प्रस्तर इति प्रस्तरः भवति ऐक्षवी इति तिरश्ची इति प्रजापतेरिति प्रजापतेः एवातत् चक्षुः समिति भरति देवाः वै याः आहुतिरित्याहुतिः अजुहवुः ताः असुराः निष्कामम् आदन्ते देवाः कार्ष्मर्यम् अपश्यन् कर्मण्यः वै कर्म एनेन कुर्वीत इति ते कार्ष्मर्यमयानिति कार्ष्मर्यमयान् परिधीनिति परिधीन् अकुर्वत तैः वै ते रक्षागुंसि अपेति अघ्नत यत् कार्ष्मर्यमया इति कार्ष्मर्यमयाः परिधय इति परिधयः भवन्ति रक्षसाम् अपहत्य इत्यपहत्यै समिति स्पर्शयति रक्षसाम् अनन्ववचारायेत्यननु अवचाराय न पुरस्तात् परीति दधाति आदित्यः हि एव उद्यन्नित्युत यन् पुरस्तात् रक्षागुंसि अपहन्तीत्यपहन्ति ऊर्ध्वे इति समिधाविति समिधौ एति दधाति उपरिष्टात् एव रक्षागुंसि अपेति हन्ति यजुषा अन्याम् तूष्णीम् अन्याम् मिथुनत्वायेति मिथुनत्वाय द्वे इति एति दधाति द्विपादिति द्विपात् यजमानः प्रतिष्ठित्य इति प्रतिष्ठित्यै ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति अग्निः च वै एतौ सोमः च कथा सोमाय आतिथ्यं क्रियते न अग्नये इति यत् अग्नौ अग्निं मथित्वा प्रहरतीति प्रहरति तेन एव अग्नये आतिथ्यं क्रियते अथो इति खलु आहुः अग्निः सर्वाः देवताः इति यत् हविः आसाद्येत्य आसाद्य अग्निं मन्थति हव्याय एव आसन्नायेत्यासन्नाय सर्वाः देवताः जनयति देवासुरा इति देवा असुराः संयत्ता इति संयत्ताः आसन् ते देवाः मिथः विप्रिया इति विप्रियाः आसन् ते अन्यः अन्यस्मै ज्यैष्ठ्याय अतिष्ठमानाः पञ्चधेति पञ्चाधा वीति अक्रामन् अग्निः वसुभिरिति वसुभिः सोमः रुद्रैः इन्द्रः मरुद्भिरिति मरुद्भिः वरुणः आदित्यैः बृहस्पतिः विश्वैः देवैः ते अमन्यन्त असुरेभ्यः वै इदं भ्रातृव्येभ्यः रध्यामः यत् मिथः विप्रिया इति विप्रियाः स्मः याः नः इमाः प्रियाः तनुवः ताः समवद्यामः इति सम् अवद्यामहै ताभ्यः सह निर्तिऋच्छात् यः नः प्रथमः अन्यः अन्यस्मै दृश्यात् इति तस्मात् यः सतानो नप्त्रिणामिति सा तानो नप्त्रिणाम् प्रथमः दृश्यति सः आर्तिम् एति ऋच्छति यत् तानो नप्त्रमिति तानो नप्त्रम्
समवद्यतीति सम् अवद्यति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना आपरेति अस्य भ्रातृव्यः भवति पञ्चाकृत्वः अवेति द्यति पञ्चधेति पञ्चाधा हि ते तत् समवाद्यन्तेति सम् अवाद्यन्त अथो इति पञ्चा अक्षरेति पञ्चा अक्षरा पंक्तिः पाङ्क्तः यज्ञः यज्ञम् एव अवेति रुन्धे आपतय इत्यापतये त्वा गृह्णामि इति आह प्राण इति प्राणः वै आपतिरित्यापतिः प्राणमिति प्राणम् एव प्रीणाति परिपतय इति परिपतये इति आह मनः वै परिपतिरिति परिपतिः मनः एव प्रीणाति तनु नप्त्र इति तनु नप्त्रे इति आह तनुवः हि ते ताः समवाद्यन्तेति सम् अवाद्यन्त शाक्वराय इति आह शक्त्यै हि ते ताः समवाद्यन्तेति सम् अवाद्यन्त शक्मन् ओजिष्ठाय इति आह ओजिष्ठं हि ते तत् आत्मनः समवाद्यन्तेति सम् अवाद्यन्त अनाधृष्टमित्यनाधृष्टम् असि अनाधृष्यमित्यनाधृष्यम् इति आह अनाधृष्टमित्यनाधृष्टम् हि एतत् अनाधृष्यमित्यनाधृष्यम् देवानाम् ओजः इति आह देवानां हि एतत् ओजः अभिषस्तिपा इत्यभिषस्तिपाः अभिषस्तेन्यमित्यनभिषस्तेन्यम् इति आह अभिषस्तिपा इत्यभिषस्तिपाः हि एतत् अनभिषस्तेन्यमित्यनभिषस्तेन्यम् अन्विति मे दीक्षां दीक्षापतिरिति दीक्षापतिः मन्यताम् इति आह यथा यजुरिति यथा यजुः एव एतत् घृतं खलु वै देवा
ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लिप्तं क्लिप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभा नाभान् संभान् ज्योतिष्मागस्तेजस्वा नातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः శోభనాలు నీకు నతనికి తగును నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 రామనామవతనిది రామము నీవైతే
आह देवानां हि एतत् ओजः अभिषस्तिप इत्यभिषस्तिपाः अनभिषस्तेन्यमित्यनभिषस्तेन्यम् इति आह अभिषस्तिप इत्यभिषस्तिपाः हि एतत् अनभिषस्तेन्यमित्यनभिषस्तेन्यम् अन्विति मे दीक्षां दीक्षापतिरिति दीक्षापतिः मन्यताम् इति आह यथा यजुरिति यथा यजुः एव एतत् घृतं वै देवाः वज्रं कृत्वा सोमम् अघ्नन् अन्तिकम् इव खलु वै अस्य एतत् चरन्ति यत् तानो नप्त्रेणेति तानो नप्त्रेण प्रचरन्तीति प्रचरन्ति अगुंशुरगुंशुरित्यगुंशुः अगुंशुः ते देवा सोमा एति प्यायताम् इति आह यत् एव अस्य अपुवायते यत् मीयते तत् एव अस्य एतेन एति प्याययति एति तुभ्यम् इन्द्रः प्यायताम् एति त्वम् इन्द्राय प्यायस्व इति आह उभौ एव इन्द्रं च सोमं च एति प्याययति एति प्यायय सखीन् सन्या मेधया इति आह ऋत्विजः वै अस्य सखायः तान् एव एति प्याययति स्वस्ति ते देवा सोमा सुत्याम् अशीया इति आह आशिषमित्य आशिषम् एव एताम् एति शास्ते प्रेति वै एते अस्मात् लोकात् च्यवन्ते ये सोमम् आप्याययन्तीत्याप्याययन्ति अन्तरिक्षदेवत्य इत्यन्तरिक्ष देवत्यः हि सोमः आप्यायित इत्याप्यायितः एष्टः रायः प्रेति इषे भगाय इति आह द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्याम् एव नमस्कृत्येति नमः कृत्य अस्मिन् लोके प्रतीति तिष्ठन्ति देवासुरा इति देवा असुराः संयत्ता इति संयत्ताः आसन् ते देवाः बिभ्यतः अग्निं प्रेति अविशन् तस्मात् आहुः अग्निः सर्वाः देवताः इति ते अग्निम् एव परूथं कृत्वा असुरान् अभीति अभवन् अग्निम् इव खलु वै एषः प्रेति विशति निर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయలమేల్ మంగా గుట్టుకలదానికి